Keep your spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh. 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 ॐ श्री गणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री गुरुभ्यो नमः। समस्तजनकल्याणे निरतं करुणामयं नमामि चिन्मयं देवं सद्गुरुं ब्रह्मविद्वरं सद्गुरुं ब्रह्मविद्वरं यो अन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् प्राणान्नमो भगवते पुरुषाय तुभ्यम् ॐ नमो भगवते वासुदेवाय शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणम् कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियम् कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे पृथासुतम् सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः रमापतिपदां भोज परिस्फुरति मानसं सेनापतिमहं वन्दे विश्वक्सेनं निरन्तरम् प्रह्लादनारद पराशर पुण्डरीक व्यासम्बरीश शुक शौनक भीष्मदाल्भ्यान् रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानि मान् परमभागवतान् स्मरामि ॐ नमो भगवते वासुदेवाय जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदायादिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोज्झितकैतवोऽत्र परमः निर्मत्सराणां सताम् वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते प्रकृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतान्तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनाम् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः नमः पङ्कजनाभाय नमः पङ्कजमालिने
नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये यस्य भगवताख्या सर्वेषां भक्तिदानृणां स एव करुणा सिन्धुः बोधितात्मा गुरुर्मम तस्मै श्रीवासुदेवाय धरणीसुररूपिणे गुरुवायुपुरेशाय तुभ्यं श्रीगुरवे नमः शङ्खचक्रगदा पद्मधारिणे गुरुरूपिणे गुरुवायुपुरेशाय वासुदेवाय ते नमः संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात् श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव शुकरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत् कथा प्रकाशेन मदज्ञानं विनाशय पीताम्बरं करविराजितचक्रशङ्खं कौमोदकी सरसिजं करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि वातालयेशमनिशं हृदि भावयामि Pranams to the Lord. Pranams to all the Mahatmas in tonight's Srimad Bhagavad Mahapuran session. We are in still first skanda only. And we have finished first 15 chapters. 16th chapter we had begun last session. We have completed 18 mantras. So we'll straight away say, start from the 19th mantra to see what Dharma has to say. Okay. Volunteers, please raise your hands. Everyone see Sanjeev. धर्म उवाच धर्म उवाच कच्चिद्भद्रे नामयात्मनः कच्चिद्भद्रे नामयात्मनः ते विच्छायासि म्लायते षण्मुखेन ते विच्छायसि म्लायते षण्मुखेन आलक्ष्ये भवति मन्तराधिं दूरे आलक्ष्ये भवति मन्तराधिं दूरे बन्धुं शोचसि कञ्चनाम्ब बन्धुं शोचसि कञ्चनाम्ब. Give me a minute. We will try to stop it at te and Dure will take it in this pada and say Kachid bhadre namayatmanaste. कच्चिद्भद्रे नामयात्मनस्ते Vichhayase mlayate shanmukhena विच्छायासि म्लायते षण्मुखेन आरक्षये भवतीमन्तराधिम् आलक्ष्ये भवतीमन्तराधिम् दूरे बन्धुं शोचसि कञ्चनाम्ब दूरे बन्धुं शोचसि कञ्चनाम्ब पादैर्न्यूनं शोचसि मयिकपादम् पादैर्न्यूनं शोचसि मैकपादम् आत्मानं वा वृषलैर्भोक्ष्यमाणम् आत्मानं वा वृषलैर्भोक्ष्यमाणम् आहोसुरादीन् हृतयज्ञभागान् आहोसुरादीन् हृतयज्ञभागान् प्रजा उत स्विन्मघवत्यवर्षति प्रजा उत स्विन्मघयर्मघवत्यवर्षति अरक्ष्यमाणा स्त्रियौर्विबालान् अरक्ष्यमाणां स्त्रिय उर्विबालान् अरक्ष्यमाणा स्त्रिय अरक्ष्यमाणा स्त्रिय उर्विबालान्
शोचस्यथो पुरुषादैररिवर्तनम् शोचस्यथो पुरुषादैरिवार्तान् I'm saying. Just give me a minute. I changed my specs, but I'm not saying what I'm just guessing the word. Sorry. अरक्षमाणा स्त्रियौर्विबालान् अरक्ष्यमाणास्त्रियवूर्विबालान् शोचस्यथो पुरुषादैरिवार्तान् शोचस्यथो पुरुषादैरिवार्तान् वाचन् देवीं ब्रह्मकुले कुकर्मणि वाचन् देवीं ब्रह्मकुले कुकर्मण्य कुकर्म कुकर्मणि कुकर कुकर्मणि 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 ब्रह्मकुले कुकर्मणि वाचन् देवीं ब्रह्मकुले कुकर्मणि वाचन् देवीं ब्रह्मकुले कुकर्मणि देवीं दीर्घ अब्रह्मण्ये राजकुले कुलाग्र्याम् अब्रह्मण्ये राजकुले कुलाग्रयान् कुलाग्रयान् कुलाग्र्यान् ग्रहा रा अब्रह्मण्ये राजकुले कुलाग्रयान् कुला कुला कुलाग्रयान् कुलाग्र्यान् अग्र्यान् अब्रह्मण्ये राजकुले कुलाग्र्यान् करेक्ट किं क्षत्रबन्धून् कलिनोपसृष्टान् किं क्षत्रबन्धून् कलिनोपसृष्टान् राष्ट्राणि वा तैरवरोपितानि राष्ट्राणि वा तैरवरोपितानि इतस्ततो वाशनपानवासः इतस्ततो वाशनपानवासः स्नानव्यवायोन्मुखजीवलोकम् स्नानव्यवायोन्मुखजीवलोकम् यद्वाम्बते भूरिभरावतार कृतावतारस्य हरेर्धरित्री ऑल टुगेदर यद्वाम्बते भूरिभरावतारकृतावतारस्य हरेर्धरित्री अन्तर्हितस्य स्मरति विसृष्टा अन्तर्हितस्य स्मरति विसृष्टा कर्माणि निर्वाणविलम्बितानि कर्माणि निर्वाणविलम्बितानि इदं ममाचक्ष्वतवाधिमूलम् इदं ममाचक्ष्वतवाधिमूलम् वसुन्धरे येन विकर्षितासि वसुन्धरे येन विकर्षितासि कालेन वाते बलिनां बलीयसा कालेन वाते बलिनां बलीयसा सुरार्चितं किं हृतमम्ब सौभगम् सुरार्चितं किं हृतमम्ब सौभगम् धर्म उवाच कच्चिद्भद्रे नामयमात्मनस्ते विच्छायासि म्लायते षण्मुखेन आलक्ष्ये भवतीमन्तराधिं दूरे बन्धुं शोचसि कञ्चनाम्ब पादैर्न्यूनं शोचसि मैकपादम् आत्मानं वा वृषलैर्भोक्ष्यमाणम् आहोसुरादीन् हृतयज्ञभागान् प्रजा उतस्मिन्मघवत्यवर्षति अरक्ष्यमाणां स्त्रिय ऊर्विबालान् शोचस्यथो पुरुषादैरिवार्तान् वाचन् देवीं ब्रह्मकुले कुकर्मणि अब्रह्मण्ये राजकुले कुलाग्रयान् किं क्षत्रबन्धून् कलिनोपसृष्टान् राष्ट्राणि वा तैरवरोपितानि इतस्ततो वाशनपानवासस्नानव्यवायोन्मुखजीवलोकम् यद्वाम्बते भूरिभरावतारकृतावतारस्य हरेर्धरित्री अन्तर्हितस्य स्मरति विसृष्टा कर्माणि निर्वाणविलम्बितानि
इदं ममाचक्ष्वतवाधिमूलम् वसुन्धरे येन विकर्षितासि कालेन वाते बलिनां बलीयसा सुरार्चितं किं हृतमम्ब सौभगम्. You have to do the meaning. Dharma said, "Are you keeping well, good lady? With your somewhat withering face, you look quite pale. I perceive there is agony in your heart. Do you grieve for some relation living at a distance from you, madam? It may be you are sorrowing for me, deprived as I am of three of my feet and left with but one. Or you may be feeling sorry for yourself, knowing that Shudras are going to rule over you hereafter. Or you are grieving for the gods and other heavenly beings that have been robbed of their share in sacrifices. Or do you sorrow for the people who are suffering due to Indra, the god of rain, withholding rain? Do you feel concerned for women who are unprotected by their husbands, or for children who are being persecuted by their own parents, as if by man-eating demons? Or are you sorry for the goddess of speech that has fallen in the hands of Brahmanas of reproachful conduct, or for the foremost Brahmanas who are in the service of royal houses that have no respect for the Brahmana race? Again, do you grieve for the fallen Kshatriyas dominated by Kali, or for the kingdoms that have been devastated by them? Or do you sorrow for the world of living beings who are intent upon eating and drinking, clothing and washing themselves, or on sexual intercourse, disregarding all barriers? Or deserted by Sri Hari, Sri Krishna, who had come down to the mortal plane only in order to relieve your onerous burden and has now vanished out of sight? Mother Earth, are you reminded of his exploits, the very thought of which is conducive to final beatitude? Tell me, Earth, the storehouse of all riches, the cause of your mental agony, on account of which you look so emaciated. Or is it that time, who is more powerful than all powerful beings, has robbed you, Mother, of your good fortune, which was once extolled even by the gods? धर्म उवाच कच्चिद्भद्रे नाम यात्मनस्ते विच्छायासि म्लायते षण्मुखेन आलक्ष्ये भवतीमन्तराधिम् दूरे बन्धुं शोचसि कञ्चनाम्ब पादैर्न्यूनं शोचसि मयिकपादम् आत्मानं वा वृषलैर्भोक्ष्यमाणम् आहोसुरादीन् हृतयज्ञभागान् प्रजा उतस्विन्मघवत्यवर्षति वरक्षमाणा स्त्रियौर्विबालान् शो शोचस्यथो पुरुषादैरिवार्तान् वाचन् देवीं ब्रह्मकुले कुकर्मणि अब्रह्मण्ये राजकुले कुलाग्र्यान् किंक्षत्रबन्धून् कलिनोपसृष्टान् राष्ट्राणि वा तैरवरोपितानि इतस्ततो वाशनपानवासः स्नानव्यवायोन्मुखजीवलोकम् यद्वाम्बते भूरि भरावतारकृतावतारस्य हरेर्धरित्री अन्तर्हितस्य स्मरति विसृष्टा कर्माणि निर्वाणविलम्बितानि इदं ममाचक्ष्वतवाधिमूलम् वसुन्धरे येन विकर्षितासि कालेन वाते बलिनां बलीयसा सुरार्चितं किं हृतमम्ब सौभागम् सुरार्चितं किं हृतमम्ब सौभगम् धरण्युवाच Haranya uvacha, धरण्युवाच Dharanyuvacha, भवान् हि वेद तत्सर्वम् Bhavan hi veda tat sarvam, यन्मान् धर्मान् पृच्छसि Yanman dharmanuprichhasi, चतुर्भिर्वर्तसे येन Chaturbhirvartase yena, पादैर्लोकसुखावहैः Padairloka sukhavahaihi, सत्यं शौचं दया क्षान्तिः
सत्यं शौचं दया क्षान्तिः त्यागः सन्तोष आर्जवम् त्यागः सन्तोष आर्जवम् शमोदमस्तपः साम्यम् शमोदमस्तपः साम्यम् तितिक्षोपरतिश्रुतम् तितिक्षोपरतिश्रुतम् ज्ञानं विरक्तिरैश्वर्यम् ज्ञानं विरक्तिरैश्वर्यम् शौर्यं तेजो बलं स्मृतिः शौर्यं तेजो बलं स्मृतिः स्वातन्त्र्यं कौशलं कान्तिः स्वातन्त्र्यं कौशलं कान्तिः स्वातन्त्र्यं कर धैर्यं मार्दवमेव च धैर्यं मार्दवमेव च प्रागल्भ्यं प्रागल्भ्यं प्रश्रयशीलम् प्रागल्भ्यं प्रक्षयशीलम् प्रश्रयश प्रागल्भ्यं प्रक्षयशीलं you're saying prak प्रक्षय you're saying prak there is no ka prashra प्रश्रय प्रागल्भ्यं प्रश्रयशीलम् सह ओजो बलं भगः सह ओजो बलं भगः गाम्भीर्यं स्थैर्यमास्तिक्यम् गाम्भीर्यं स्थैर्यमास्तिक्यम् कीर्तेर्मानो नहङ्कृतिः कीर्तिर्मानोऽनहङ्कृतिः एते चान्ये च भगवन् एते चान्ये च भगवन् नित्या यत्र महागुणाः नित्या यत्र महागुणाः प्रार्थ्यामहत्वमिच्छद्भिः प्रार्थ्यामहत्वमिच्छद्भिः न वियन्ति स्म कर्हिचित् न वियन्ति स्म कर्हिचित् तेनाहं गुणपात्रेण तेनाहं गुणपात्रेण निवासेन साम्प्रतम् श्रीनिवासेन साम्प्रतम् शोचामि रहितं लोके अह शोचामि रहितं लोकम् शोचामि रहितं लोकम् पाप्मना कलिनेक्षितम् पाप्मना कलिनेक्षितम् आत्मानं चानुशोचामि आत्मानं चानुशोचामि भवन्तं चामरोत्तमम् भवन्तं चामरोत्तमम् देवान् पितृर्दृशीन् साधून् देवान् पितॄन् साधून् सर्वान् वर्णांस्तथाश्रमान् सर्वान् वर्णांस्तथाश्रमान् ब्रह्मादयो बहुतिथं यदपाङ्गमोक्ष कामास्तपः समचरन् भगवत्प्रपन्नाः ब्रह्मादयो बहुतिथं यदपादन् पाद पाङ्ग ब्रह्मादयो बहुतिथं यदपाङ्गमोक्षकामास्तपः समचरन् भगवत्प्रपन्नाः सा श्रीस्ववासमरविन्दवनं विहाय सा श्रीस्ववासमरविन्दन् सा मरविन्द श्रीस्ववासमरविन्दवनं विहाय सा श्रीस्ववासमरविन्दवनं विहाय यत्पादसौभगमलं भजतेऽनुरक्ता यत्पादसौभगमलं भजतेऽनुरक्ता तस्याहमब्जकुचिलाङ्कुश सोरि तस्याहमब्जकुश तस्याहमब्जकुलिशाङ्कुशकेतुकेतैः तस्याहमब्जकुलिशाङ्कुशे कुशेकतुकै अह तस्याहम् अब्जकुलिशाङ्कुशकेतुकेतैः तस्याहमब्जकुलिशाङ्कुश कुशकेतुकेतैः तस्याहमब्जकुलिशाङ्कुशकेतुकेतैः
तस्याहमब्जकुलिशाङ्कुशकेतुकेतैः श्रीमत्पदैर्भगवतः समलङ्कृताङ्गी श्रीमत्पदैर्भगवतः समलङ्कृताङ्गी श्रीनत्यरोच उपलभ्य ततो विभूतिम् श्रीनत्यरोच Three. उपलभ्य Did you say Shri? It is त्रियात three. त्रीनत्यरोच उपलभ्य ततो विभूतिम् लोकान् समां व्यसृजुदस्मयतीं तदन्ते लोकान् समां व्यसृजद्युत दुतस् दुतस्म Okay. So, Lokan Sama Vyasrujat Utsmayanti. So, Sama व्यसृज Vyusrajud Visrujad Utsmayanti Tadante. लोकान् समां व्यसृजत्युत्स्मयन्तीं तदन्ते यो वै ममाति भरमासुरवंशराज्ञाम् यो वै सममाति यो वै ममाति भरमासुरवंशराज्ञाम् सौहिणी शतपमानुददात्तमन्त्रः अक्षौ अक्षौहिणी शतमपानुददात्मतन्त्रः अक्षौहिणी शतमपानुदा ददात् अक्षौहिणी शतमपानुददात्ममन् ददात्मतन्त्रः त्वां दुःस्थमूनपदमात्मनि पौरुषेण त्वां दुःस्थमूनपदमा नकार अनुस्वार नकार त्वां दुःस्थमूनपदमात्मनि पौरुषेण सम्पादयन् यदुषुरम्यमबिभ्रदङ्गम् सम्पादयन् यदुषु रम्यबिभद्रत बि बिभ्रत बिभ्र यदुषुरम्यमबिभ्रदङ्गम् सम्पादयन् यदुषु बिभ्रतङ्गम् रम् यदुषु सम्पादयन् यदुषुरम्यमबिभ्रदङ्गम् ऐ मिस्ड् वन् सम्पादयन् यदुषु रम्यमबिभ्रद्रदङ्गम् रम्यमबिभ्रदङ्गम् सम्पादयन् यदुषु रम्यमबिभद्रदङ्गम् बिभ्रत् रम्यमबिभ्रदङ्गम् बिभ्रदङ्गम् हम्म सम्पादयन् यदुषु बिभ्रदङ्गम् हाँ रम्यमबिभ्रत् बिभ्रदङ्गम् बिभ्रदङ्गम् अबिभ्रदङ्गम् रम्यम अभिभ्रत् अङ्गम् बिभ्रदङ्गम् बिभ्र्य you are right. See, yadushu, you say yadushu, सम्पादयन् यदुषु रम्यमबि रम्यमभि रम्यमभि बिभ्रदङ्गम् बिभ्रदङ्गम् हाँ so अबिभ्रदङ्गम् अभिभ्रदङ्गम् तीनो बि ब अभि अल अबिभ्रदङ्गम् रम्यम् रम्यम् अबिभ्रदङ्गम् अबिभ्रदङ्गम् रम्यमबिभ्रदङ्गम् रम्यमबिभ्रदङ्गम् यदुषु रम्यमबिभ्रदङ्गम् यदुषु रम्यमबिभ्रदङ्गम् सम्पादयन् यदुषु रम्यमबिभ्रदङ्गम् सम्पादयन् यदुषु रम्यमबिभ्रदङ्गम् वेरि गुड् कावासहेतविरहं पुरुषोत्तमस्य का वासहेतविरहं पुरुषोत्तमस्य प्रेमावलोकरुचिरस्मितवल्गुजल्पैः प्रेमावलोकरुचिरस्मितवल्गुजल्पैः धैर्यं समानमहरन्मधुमानिनीनाम् स्थैर्यं समानमहरन्मधुमानिनीनाम्
रोमोत्सवो मम यदङ्घ्रिविटङ्कितायाः धूमोत्सवो मम यदङ्घ्रिविटकं विटकं विटं विटङ्कितायाः Correct. तयोरेवं कथयतोः तयोरेवं कथयतोः पृथिवी धर्मयोस्तदा पृथिवी धर्मयोत्सदा योस्तदा पृथिवी धर्मयोस्तदा हा. परीक्षिन्नाम राजर्षिः परीक्षिन्नाम राजर्षिः प्राप्तः प्राचीं सरस्वती प्राप्तः प्राचीं सरस्वतीम् ॐ तत्सत् इति श्रीमद्भागवते महापुराणे ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् पारमहंस्यां संहितायां प्रथमस्कन्धे प्रथमस्कन्धे पृथ्वीधर्मसंवादो नाम षोडशोऽध्यायः हरिः ओम् पृथ्वीधर्मसंवादो नाम षोडशोऽध्यायः हरिः ओम् धरण्युवाच भवान् हि वेद तत्सर्वम् भवान् हि वेद तत्सर्वम् भवान् हि वेद यत्तत्सर्वं यन्मां धर्मानुपृच्छसि चतुर्भिर्वर चतुर्भिर्वर्तसे येन पादैर्लोकसुखावहैः सत्यं शौचन्दया क्षान्तिः त्यागः सन्तोष आर्जवम् शमोदमस्तपः साम्यं तितिक्षोपरतिश्रुतम् ज्ञानं विरक्तिरैश्वर्यं शौर्यं तेजो बलं स्मृतिः स्वातन्त्र्यं कौशलं कान्तिः धैर्यं मार्दवमेव च प्राग् प्रागल्भ्यं प्रश्रयशीलं सह ओजो बलं भगः गाम्भीर्यं स्थैर्यमास्तिक्यं कीर्तिर्मानोऽनहङ्कृतिः एते चान्ये च भगवन् इत्यायत्र नित्य नित्य एते चान्ये च भगवन्नित्यायत्र महागुणाः प्रार्थ्यामहत्वमिच्छित् इच्छद्भिः प्रार्थ्यामहत्वमिच्छद्भिः न वियन्ति स्म कर्हिचित् तेनाहं गुणपात्रेण श्रीनिवासेन साम्प्रतं शोचामि रहितं लोकं पाप्मना कलिनेक्षितम् आत्मानं चानुशोचामि भवन्तं चामरोत्तमं देवान् पितॄन् ऋषीन् साधून् सर्वान् वर्णांस्तथाश्रमान् ब्रह्मादयो बहुतिथं यद्यपाङ् ब्रह्मादयो बहुतिथं यदपाङ्गमोक्षकामास्तपः समः ब्रह्मादयो बहुतिथं यदपाङ्मो यः यदपाङ्मोक्षमात् यदपाङ्गमोक्ष यदपाङ्गमोक्षकामास्तपस् the tune went wrong ओके ब्रह्मादयो ब्रह्मादयो बहुतिथं यदपाङ्गमोक्ष कामास्तपः समचरन् भगवत्प्रपन्नाः ब्रह्मादयो बहुतिथं ब्रह्मा ब्रह्मा ब्रह्मादयो बहुतिथं यदपाङ्गमोक्षमात् पाङ्गमोक्ष मोक्ष ब्रह्मादयो बहुतिथं यदपाङ्गमोक्ष कामा ब्रह्मादयो बहुतिथं यदपाङ्गमोक्ष कामास्तपः समचरन् भगवत्प्रपन्नाः सा श्रीस्ववासमरविन्दवनं विहाय यत्पादसौभगमलं भजते नुरक्ता
कुलिशाङ्कुशकेतुकेतैः श्रीमत्पदैर्भगवतः समलङ्कृताङ्गी श्रीनत्यरोच Three. There is no sh. त्रि Three. त्रीनत्यरोच उपलभ्य ततो विभूतिं लोकान् समां व्यसृजत्तुत्स्मयन्तीन् Tadante. उत्स्मयतीं तदन्ते विस्मयतीं तदन्ते यो वै ममातिभिर यो वै ममातिभरमासुरवंशराज्ञाम् अक्षौहिणीशतमपानुददात्मतन्त्रः त्वां दुःस्थमूनपदमात्मनि पौरुषेण सम्पादयन् यदुषु रम्यमबिभ्रदङ्गम् का वा सहेतविरहं पुरुषोत्तमस्य प्रेमावलोकरुचिरस्मितवल्गुजैल्पैः का वा सहेतविरहं पुरुषोत्तमस्य प्रेमावलोकरुचिरस्मितवल्गुजल्पैः I read again. No, you got it स्थैर्यं corrected. That was correct. स्थैर्यं समानमहरन्मधुमानिनीनां रोमोत्सवो मम विटङ्कितायाः तयोरेवं Uh-huh. कथयतो No, that tune. तय तयो Ro तयोरे रोमोत्सवो मम यदङ्घ्रिविटङ्कितायाः रोमोत्सवो मम यदङ्घ्रिविटङ्कितायाः तयोरे तयोरेवं कथयतोः न्यू श्लोक तयोरेवं कथयतो पृथिवीर्धम no तयोरेवं कथयतोः तयोरेवं कथयथो यत्कथयतोः पृथिवी पृथिवीर्धर्मयोस्तदा परीक्ष विधर्मयोस्तदा पृथिवीर्धर्मयोस्तदा परीक्षिन्नामजाजर्षिः राजर्षिः परीक्षिन्नामजाजर्षिः no why you are saying jajar राज परीक्षिन्नाम राजर्षिः परीक्षिन्नाम राजर्षिः प्राप्तः प्राचीं सरस्वतीम् ॐ तत्सत् इति श्रीमद्भगवते महापुराणे श्रीमद्भागवते महापुराणे what happened ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पृथिवीधर्मसंवादो पृथ्वी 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 no पृथ्वीधर्मसंवादो नाम षोडशोऽध्यायः हरिः ओम् Earth replied, Dharma, you surely know all that you ask me. It was due to him, Sri Krishna, that you were endowed with all your 4 feet that were conducive to the happiness of the world. Nay, truthfulness, purity, compassion, forbearance, liberality, contentment, guilelessness, composure of mind, subjugation of the senses, austerity, evenness of temper, endurance, quietism, sacred knowledge, self-realization, dispassion, lordship, heroism, majesty, strength, right judgment, independence, dexterity, loveliness of form, fortitude, gentleness of disposition, exceptional intelligence, modesty, amiability, quickness of mind, acuteness of the senses and bodily vigor, good fortune, sobriety, steadiness, reverence, good reputation, respectability, and absence of egotism. These and many other excellent virtues which are sought by men aspiring for greatness are ever present in him and never decline. O Blessed One, by him who is the receptacle of all noble qualities and the abode of Shri, the goddess of prosperity,
has the world been deserted today and has thus fallen under the eye of the wicked Kali. It is such a world that I am grieving for. I am equally concerned for myself, for you, the chief of divinities, and the other gods, manes, sages, and holy men, as well as for the generality of men belonging to all grades of society and stages of life. Though exclusively devoted to the Lord Brahma and other gods, practiced austere penance for a long time in order to secure a kind look from Shri. Even that Shri seeks with excessive fondness the lovely shade of his feet, leaving her home in the bed of lotuses, exquisitely adorned by the glorious feet of the same divine Lord that bore the marks of a lotus, thunderbolt, gourd, and flag, and deriving great splendor through them. I once outshone all the three worlds, and when that good luck ceased, he forsook me, proud as I was of my great fortune. Absolutely independent as he is, he assumed a charming personality in the race of Yadu in order to make you whole as a part of his own being by his own might, finding you grieved at the loss of your 2 feet. Nay, he removed my oppressive burden in the shape of 100 Akshauhinis of kings who belonged to the demon race in their previous incarnation. What woman could bear separation from that supreme person who stole away by his endearing looks, bright smiles, and sweet words the patience as well as the pride of loving and proud ladies like Satyabhama and others, and adorned by whose footprints I feel a thrill of joy? As Mother Earth and Dharma were thus talking, the royal sage Parikshit arrived at the bank of the Saraswati, where it flows towards the east. Thus ends the 16th discourse entitled The Dialogue Between Goddess Earth and Dharma in Book 1 of the great and glorious Bhagavata Purana, otherwise known as the Paramahamsa Samhita. Thank you, Sajid. धरण्युवाच भवान् हि वेद तत्सर्वं यन्मान् धर्मान् पृच्छसि चतुर्भिर्वर्तसे येन पादैर्लोकसुखावहैः सत्यं शौचं दया क्षान्तिः त्यागः सन्तोष आर्जवं शमोदमस्तपः साम्यं तितिक्षोपरतिश्रुतं ज्ञानं विरक्तिरैश्वर्यं शौर्यं तेजो बलं स्मृतिः स्वातन्त्र्यं कौशलं कान्तिः धैर्यं मार्दवमेव च प्रागल्भ्यं प्रागल्भ्यं प्रश्रयशीलं सह ओजो बलं भगः गाम्भीर्यं स्थैर्यमास्तिक्यं कीर्तिर्मानोऽनहङ्कृतिः एते चान्ये च भगवन् नित्या यत्र महागुणाः प्रार्थ्या महत्त्वमिच्छद्भिः न वियन्ति स्म कर्हिचित् तेनाहं गुणपात्रेण श्रीनिवासेन साम्प्रतं शोचामि रहितं लोकम् पाप्मना कलिनेक्षितम् आत्मानं चानुशोचामि भवन्तं चामरोत्तमम् देवान् पितॄन् ऋषीन् साधून् सर्वान् वर्णांस्तथाश्रमान् ब्रह्मादयो बहुतिथै यदपाङ्गमोक्ष कामास्तपः समचरन् भगवत्प्रपन्नाः सा श्रीस्ववासमरविन्दवनं विहाय यत्पादसौभगमलं भजतेऽनुरक्ता तस्याहमब्जकुलिशाङ्कुशकेतुकेतैः श्रीमत्पदैर्भगवतः समलङ्कृताङ्गी त्रीनत्यरोचौपलभ्य ततो विभूतिम् लोकान् समां व्यसृजदुत्स्मयन्तीं तदन्ते यो वै ममातिभरमासुरवंशराज्ञाम् अक्षौहिणी शतमपानुददात्मतन्त्रः त्वां दुःस्थमूनपदमात्मनि पौरुषेण सम्पादयन् यदुषुरम्यमबिभ्रदङ्गम् कावासहेतविरहं पुरुषोत्तमस्य प्रेमावलोकरुचिरस्मितवल्गुजल्पैः स्थैर्यं समानमहरन्मधुमानिनीनाम् प्रोमोत्सवो मम यदङ्घ्रिबिटङ्कितायाः तयोरेवं कथयतोः पृथिवीधर्मयोस्तदा परीक्षेन्नाम राजर्षिः प्राप्तः प्राचीं सरस्वतीम् ॐ तत्सत्
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पृथ्वीधर्मसंवादो नाम षोडशोऽध्यायः। सदा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते। So with His grace, we have completed the last week's portion, not the last week, the week before. Let's dive into the next chapter, Rajashima. Oops, sorry. Somebody, you want me to? Yes, your hand was raised first. Anupama, I'll come to you after, please. ॐ अथ सप्तदशोऽध्यायः। ॐ अथ सप्तदशोऽध्यायः। सूत उवाच सूत उवाच तत्र गोमिथुनौ राजा तत्र गोमिथुनं राजा अन्यमानमनाथवत् हन्यमानमनाथवत् दण्डहस्तं च वृषलम् दण्डहस्तं च वृषलम् ददृशे नृपलाञ्छनम् ददृशे नृपलाञ्छनम् वृषं मृणालधवलम् वृषं मृणालधवलम् मेहन्तमिव बिभ्यतम् मेहन्तमिव बिभ्यतम् वेपमानं पदैकेन वेपमानं पदैकेन सीदन्तं शूद्रताडितम् सीदन्तं शूद्रताडितम् गाञ्चधर्मदुघान्दीनाम् गाञ्चधर्मदुःखान्दीनाम् कृशं शूद्रपदाहताम् वृषं शूद्रपदाहताम् विवत्सां साश्रुवदनाम् विवत्सां साश्रुवदनाम् क्षामायवमिच्छतीम् क्षामायवसमिच्छतीम् क्षामायवसमिच्छतीम् पप्रच्छ रथमारूढः पप्रच्छ रथमारूढः कार्तस्वरपरिच्छदम् कात्तस्वरपरिच्छदम् मेघगम्भीरया वाचा मेघगम्भीरया वाचा समारोपितकार्मुकः समारोपितकार्मुकः कस्त्वं मच्छरणे लोके There is Rajo Vacha is there on the top. I don't have that. Okay. So before this Kastvam Macharane, there is Rajovacha. After the fifth line, fifth verse is there, no? Before that, Rajo Vacha is there. After Samaropita Karmukaha, then Rajovacha comes. Yes, Rajo Vacha is there. Okay. Then in my book it is not there. Let us add it. I will check it in the Moola. Rajovacha. Rajo Vacha. Kastvam Macharane loke. Kastvam Macharane loke. Balabhyamsya balan bali. Baladhamsya balan bali. नरदेवोऽस्मि वेषेण नरदेवोऽसि वेषेण नटवत्कर्मणा द्विजः नटवत्कर्मणा द्विजः कस्त्वं कृष्णे गते दूरम् यस्त्वं कृष्णे गते दूरम् You have yastvam, I have kastvam. Kastvam? Yastvam is there in my book. I don't know which one And in you the want me. previous verse, was it kastvam? In the number 5, did it start with kastvam? Yeah, it is kastvam. The starting was kastvam for the fifth one, whereas yastvam for the sixth one. Then let me see. You can consult the other people also. What do they have? I have no idea. What you have? Mine both is Both is ka only? Okay. Okay, Shall I correct? Shall I correct, ma'am? Yes, Tvam in the Moola.
Yastvam in the moolam, Yeah. then we will stick to ya only. We'll stick to the moolam. Don't correct. We all will correct. Okay. Yastvam. So So fifth we'll make one it. is Kastvam, sixth one is Yastvam. Okay. Fair. And in the moolam, there is Rajovacha Veena. No, it's not there. Shall I then strike off? I'll check in the So- Ramakrishna Mission book. Okay. Let Veena come back. We'll continue. Yastvam Krishne gate duram. Yastvam Krishne gate duram. Sah Gandiva dhanvana. Saha Gandiva dhanvana. Shochosya shochan rahasi. Shocho swashochan rahasi. Shochosya. Sochosya socian rahasi. Praharan vadhamarhasi. Praharan vathamarhasi. Continue. Tvamba. Shall I continue from the beginning? Yes. All together. 1 minute. Vadhamarhasi. Till 6th. Yes. Sorry, there is no Rajovacha in the other one also. Okay. So then we can strike it off. We no need to add Rajovacha. Okay. Suta uvacha tatra gomithunan raja hanyamanamanadhavat dandahastanna vrishalam tadrusen rupalanchanam vrisham mrunāladhavalam mehantamiva bhibhyatam vepamanam padaikena sidantan shudratāditam Panchadharma dinam Prusham Sudrapadahatam Vivatsam Shashruvadanam Shamayavasamichatim Prapracharadhamarudha Kartasvara Parichadam Mega Gambhiraya Vacha Samaropita Karmukaha Kastvam Macharane Loke Ailadham. Oh, sorry. Kastvam Macharane Loke Baladhamsya Balan Bali Naradevosi Veshena Natavat Karmana Dvijaha Yastvam Krishne Gate Duram Sahagandi Vadhanvana Shochosya Shochyan Rahasi Praharan Vadhamarhasi. Very good. Sajivji. Suta said, there on the bank of the Saraswati, the king Parikshit saw a Shudra bearing the insignia of royalty and with a club in his hand, belaboring a cow and a bull as though they had no protector. The bull, who was white as a lotus stalk and stood with difficulty on one leg alone, was seen trembling and urinating as it were with fear while being beaten by the Shudra. As for the cow, who yields materials in the shape of milk, ghee, etc., useful for religious acts, the king found her most miserable, being kicked by the Shudra and bereft of her calf. Her cheeks were bathed in tears, and she had grown very lean and thin and was hungry. Mounted on his gold-plated car and stringing his bow, he challenged the tyrant in accents deep as the rumbling of a cloud. Who are you that are powerful enough to strike the weak so violently in this land protected by me? Like an actor on the stage, you have put on the garb of a king, but by your action, you are a Shudra. By striking harmless creatures in a lonely place and at a time when Sri Krishna has gone far away, along with Arjuna, the wielder of the Gandiva bow, you have proved yourself to be an offender and therefore deserve to be slain. So I was saying, so those words are said by the king only. Rajovacha, when Rajeshri Man had said that the king has said, means Parikshit Raja has asked those questions. Okay, we'll keep it in mind. Sutavacha
तत्र गोमिथुनौ राजा हन्यमानमनाथवत् दण्डहस्तं च वृषलं ददृशे नृपलाञ्छनं वृषं मृणालधवलं मेहन्तमिव बिभ्यतं वेपमानं पदैकेन सीदन्तं शूद्रताडितं गाञ्चधर्मदुघान्दीनां वृषं शूद्रपदाहता विवत्सांसाश्वदनां क्षामां यवसमिच्छति वप्रच्छरथमारूढः कार्तस्वरपरिच्छदं मेघगम्भीरया वाचा समारोपितकार्मुकः कस्त्वं मच्छरणे लोके बलाधंस्य बलान् नरदेवोऽसि वेषेण नटवत्कर्मणा द्विजः यस्त्वं कृष्णे गते दूरं सह गाण्डीव धन्वना शोचोऽस्य शोचान् रहसि प्रहरन् वधमर्हसि कंटिन्यू मा त्वं वा मृणालधवलः त्वं वा मृणालधवलः पादैर्न्यूनः पदाचरन् पादैर्यूनः पदाचरन् Again? पादैर्यूनः पदाचरन् न्यून पादैर्न्यून पादैर्न्यूनः पदाचरन् वृषरूपेण किं कश्चेत् वृषरूपेण किं कश्चित् देवो नः परिखेदयन् देवो नः परिखेदयन् न जातु पौरवेन्द्राणाम् न जातु पौरवेन्द्राणाम् दोर्दण्डपरिरम्भिते दोर्दण्डपरिरम्भिते भूतलेऽनुपतन्त्यस्मिन् भूतलेऽनुपतन्त्यस्मिन् विना ते प्राणिनां शुचः विना ते प्राणिनां शुचः मा सौरभेयानुशुचः मा सौरभेयानुशुचः ये तु ते वृषलाद्भयम् ये तु ते वृषलाद्भयम् ये तु ये तु ते ये वृषलाद्भयम् देव्ये तु ओके ये तु ते वृषलाद्भयम् मारोदीरं बभद्रन्ते मारोदीरं बभद्रन्ते फलानां महिषास्तरी खलानां महिषास्तरी यस्य राष्ट्रे प्रजाः सर्वाः यस्य राष्ट्रे प्रजा सर्वाः त्रस्यन्ते साध्व्यसाधुभिः प्रस्यन्ते साध्व्यसाधुभिः तस्य मत्तस्य नश्यन्ति तस्य मत्तस्य नश्यन्ति कीर्तिरार्युर्भगो गतिः कीर्तिरायुर्भगो गतिः एष राज्ञां परो धर्मः एष राज्ञः परो धर्मः एष राज्ञां परो राज्ञाम् अनुस्वार एष राज्ञां परो धर्मः ह्यार्तानामार्तिनिग्रहः ह्यार्तानामार्तिनिग्रहः अत एनं वधिष्यामि अत एनं वधिष्यामि भूतद्रुहमसत्तमम् भूतद्रुहमसत्तमम् को वृश्चत्तव पादांस्त्रीन् को वृश्चत्तव वृश्चत् को ओके को वृश्चत्तव पादांस्त्रीन् सौरभेय चतुष्पद सौरभेय चतुष्पद मा भूवंस्त्वादृशा राष्ट्रे मा भूवंस्त्वादृशा राष्ट्रे राज्ञां कृष्णानुवर्तिनाम् राज्ञां कृष्णानुवर्तिनाम् राज्ञा अनुस्वारं नकार राज्ञां कृष्णानुवर्तिनाम्
राज्ञां कृष्णानुवर्तिनाम् आख्याहि वृषभद्रं वः आख्याहि वृषभद्रं वः साधूनामकृतागसाम् साधूनामकृतागसाम् आत्मवैरूप्यकर्तारम् आत्मवैरूप्यकर्तारम् पार्थानां कीर्तिदूषणम् पार्थानां कीर्तिदूषणम् जनेनागस्य घञ्युञ्जन् जनेनागस्य घयुञ्जन् जनेनागस्य घञ्युञ्जन् जनेनागस्य घयुञ्जन् सर्वतोऽस्य च मद्भयम् सर्वतोऽस्य च मद्भयम् साधूनां भद्रमेव स्यात् साधूनां भद्रमेव स्यात् असाधुदमने कृते असाधुमने कृते असाधुदमने असाधुदमने कृते करेक्ट अनागस्विह भूतेषु अनागस्त्विह भूतेषु स्विह अनागस्विह भूतेषु अनागस्विह भूतेषु य आगस्कृन्निरङ्कुशः य आगस्कृन्निरङ्कुशः आहर्तास्मि भुजौ साक्षात् एंडिंग आहर्तास्मि भुजं साक्षात् अमर्तस्यापि साङ्गदम् अ मर्तस्यापि अ साङ्गदम् अमर्तस्य अमर्त्यस्यापि साङ्गदम् राज्ञो हि परमो धर्मः राज्ञो हि परमो धर्मः स्वधर्मस्थानुपालनम् स्वधर्मस्थानुपालनम् शासतोऽन्यान् यथा शास्त्रम् शाश्वतोऽन्यान्यथा शास्त्रम् अनापद्युत्पथानिह अनापद्युत्पथानिह गुड त्वं वा मृणालधवलः पादैर्न्यूनः पदाचरन् वृषरूपेण किं कश्चित् देवो नः परिखेदयन् न जातु पौरवेन्द्राणां दुर्दण्डपरिरम्भिते भूतेऽनुपतन्त्यस्मिन् भूतले भूतले भूतलेऽनुपतन्त्यस्मिन् सारी भूतलेऽनुपतन्त्यस्मिन् पिनाते प्राणिनां शुचः मा सौरभेयानुशुचं व्येतु ते वृषलाद्भयम् मारोदीरम्भभद्रन्ते खलानां मयि शास्तरी यस्य राष्ट्रे प्रजाः सर्वाः प्रस्यन्ते त्रस्यन्ते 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 ओके यस्य राष्ट्रे प्रजाः सर्वाः त्रस्यन्ते साध्य साधुभिः साध्व्य तस्य साध्भ्य नो साध्व्य साध्य साधुभिः साध्भ्य नो साध्व्य व्य त्रस्यन्ते साध्य साध्य साध्भ्य नो साध्व्य साध्य हाँ साधुभिः करेक्ट तस्य मत्तस्य नश्यन्ति कीर्तिरायुर्भगो गतिः एष राज्ञो परो धर्मः यत्तानामात्तिनिग्रहः अत एनं वधिष्यामि भूतद्रुहमसत्तमम् को वृश्चत्तव पादांस्त्रीन् सौरभेय चतुष्पद मा भूवंस्त्वादृशा राष्ट्रे राज्ञां कृष्णानुवर्तिनाम् आख्याहि वृषभद्रं वः
साधूनां कृतागसाम् आत्मवैरुष्यकर्तारं पार्थानां कीर्तिदूषणम् जनेनागस्त्य युञ्जन् सर्वतोस्य च मद्भयम् साधूनां भद्रमेव स्यात् असाधुदमने कृते अनागस्विह भूतेषु य आगस्कृन्निरङ्कुशः आहर्तास्मि भुजं साक्षात् अमर्त्यस्यापि साङ्गदम् राज्ञो हि परमो धर्मः स्वधर्मस्थानुपालनम् शासतोऽन्यान्यथा शास्त्रम् अनापद्युत्पथामि निहा. Very good. No, very nice. It's very nice to hear you, Ma. Thank you. Over to you, Sanjay. Turning to the bull, he went on, "As for yourself, are you some divinity in the guise of a bull, white as a lotus stalk and moving on one foot only, having lost your other 3 feet, and thus causing us great sorrow? On this earth, securely guarded by the stout arms of the Paurava kings, tears were never seen to drop from the eyes of creatures other than you. Grieve no more, O bull. Let your fear of the Shudra be gone. Weep not, mother. May all be well with you, so long as I am here to punish the evildoer. The good reputation, longevity, fortune, and prospects in the other world of that wild king go to the dogs, in whose dominion, O virtuous one, the people are indiscriminately oppressed by the impious. To put an end to the suffering of the distressed, this indeed is the foremost duty of kings. Therefore, I shall slay this most wicked fellow, an enemy of living beings that he is. Who is it that amputated your 3 feet, O bull, a quadruped as you are? Let there be no afflicted souls like you in the realm of kings who are votaries of Sri Krishna. Tell me, O bull, who it was that mutilated innocent and good souls like you, and thus sullied the fair name of the Pandavas. May good come to you. He who does evil to an innocent creature must have fear from me on all sides. Pious souls are surely benefited when vile creatures are subdued. I shall certainly cut off the arm along with the armlet adorning it of the individual, be he a veritable god, who in his unbridled madness inflicts injury on harmless creatures. It is indeed the paramount duty of a monarch to protect those who stick to their own dharma, punishing according to the injunctions of the scriptures those other people who in this world have strayed from the path of virtue otherwise than in adversity. I think that Raja Uvacha having over there is making lot of sense because all these words are said by Parikshit Raja only. From that Kastvam, so all these questions, answers, and the assurance is coming from Parikshit Maharaj. So when we are starting the chapter, it is coming as Suta Uvacha. So these words are not said by Suta. These words are said by Parikshit Maharaj. So whatever we read. So I think that Raja Uvacha we should keep over there to bring more sense in understanding of who is saying it. Okay. So we will go by that. We'll keep that to make it a complete for our complete understanding. Okay, let's go ahead. त्वं वा मृणालधवलः पादैर्न्यूनः पदाचरन् वृषरूपेण किं कश्चित् देवो नः परिखेदयन् न जातु पौरवेन्द्राणां दोर्दण्डपरिरम्भिते भूतलेऽनुपतन्त्यस्मिन् विना ते प्राणिनां शुचः मा सौरभेयानुशुचः वेतु ते वृषलाद्भयम् वारोदीरं बभद्रन्ते खलानां महिषास्तरी यस्य राष्ट्रे प्रजाः सर्वाः त्रस्यन्ते साध्वसाधुभिः तस्य मत्तस्य नश्यन्ति कीर्तिरायुर्भगो गतिः एष राज्ञां परो धर्मः ह्यार्तानामार्तिनिग्रहः अत एनं वधिष्यामि भूतद्रुहमसत्तमम्
ओवृश्चत्तव पादां स्त्रीन् सौरभेय चतुष्पद मा भूवं स्वादृशा राष्ट्रे राज्ञां कृष्णानुवर्तिनाम् आख्याहि वृषभद्रं वः साधूनामकृतागसाम् आत्मवैरूप्यकर्तारम् पार्थानां कीर्तिदूषणम् जनेनाघस्य घञ्युञ्जन् सर्वतोऽस्य च मद्भयम् साधूनां भद्रमेव स्यात् असाधुदमने कृते अनागस्विह भूतेषु यागस्कुर् यागस् हरि यागस्कृन्निरङ्कुशः आहर्तास्मि भुजौ साक्षात् अमर्तस्यापि साङ्गदम् राज्ञो हि परमो धर्मः स्वधर्मस्थानुपालनम् शासतोऽन्यान् यथा शास्त्रम् अनापद्युत्पथानिह. Anupama, we'll take you for the next week. Is that okay? Yeah, sure. Okay, because we have only 3 minutes for the daily Gita. Maybe in 3 minutes we can do at least four. Why to say no to you? We'll do 4, 5 verses. Come, we'll Okay. just quickly finish. Okay, sir. So normally, if the hands are raised in the starting, I know how many verses to allocate and I divide the time. So if the hand comes late, then I have already allocated the verses, then I keep the same. But never mind, we'll do few verses for you. Okay. Dharma uvacha धर्मोवाच etadvav पाण्डवेयानाम् एतद्व पाण्डवेयानां युक्तमार्ता भयं वचः युक्तमार्ता भयं वचः येषां गुणगणैः कृष्णः येषां गुणगणैः कृष्णः दौत्यादौ भगवान् कृतः दौत्यादौ भगवान् कृतः न वयं क्लेशबीजानि न वयं क्लेशबीजानि यतः स्युः पुरुषर्षभ यतः स्युः पुरुषर्षभ पुरुषन्तं विजानीमः पुरुषन्तं विजानीमः वाक्यभेदविमोहिताः वाक्यभेदविमोहिताः केचिद्विकल्पवसनाः केचिद्विकल्पवसनाः आहुरात्मानमात्मनः आहुरात्मानमात्मनः दैवमन्ये परे कर्म दैवमन्ये परे कर्म स्वभावमपरे प्रभुम् स्वभावमपरे प्रभुम् अप्रतर्क्यादनिर्देश्यात् अप्रतर्क्यादिनिर्दश्यात् अप्र अप्रतर्क्यात् अनिर्देश्यात् so अप्रतर्क्यादनिर्देश्यात् the ending अप्रकर्यादिनिर्देश्यात् अप्रतर्क्यात् अप्रतर्क्यादनिर्देश्यात् अप्रतर्क्यादिनिर्देश्यात् करेक्ट इति केष्वपि निश्चयः इति केष्वपि निश्चयः अत्रानुरूपं राजर्षेः अत्रानुरूपं राजर्षेः विमृशस्वमनीषया विमृशस्वमनीषया सूत उवाच सूतोवाच एवं धर्मे प्रवदति एवं धर्मे प्रवदति स सम्राट् द्विजसत्तम स सम्राट् द्विजसत्तम समाहितेन मनसा समाहितेन मनसा विखेदः पर्यचष्टतम् विखेदः पर्यचष्टतम् ओके धर्मोवाच एतद्वः पाण्डवेयानां युक्तमार्ता भयं वचः येषां गुणगणैः कृष्णः दौत्यादौ भगवान् कृतः न वयं क्लेशबीजानि यतस्यायुपुरुषर्षभ पुरुषं त्वं विजानीमः वाक्यभेदविमोहिताः केचिद्विकल्पवसनाः आहुरात्मानमात्मनः
दैवमन्ये परे कर्म स्वभावमपरे प्रभुम् अप्रतक् अप्रतर्क्यादनिर्देश्यात् इति केशवपि निश्चयः केशवपि न केष्वपि केषु अपि केष्वपि निश्चयः अत्रानुरूपं राजर्षेः विमर्शस्वमनीषया विमृश मृष विमृशस्वमनीषया सूतोवाच एवं धर्मे प्रवदति स सम्राङ्ग द्विजसत्तम सम्राड् सम्राड् सम्राड द्विजसत्तम समाहितेन मनसा विखेद पर्यचष्टतम्. Okay, good. Thank you. So we will see the meaning in the next class because it's already late in Singapore and we have to leave the group for the daily Gita. And I'll also read it and we'll continue and we'll try to finish the chapter next week. Let's end the session. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Shri Krishnarpanamastu. Hari Om, everyone. Thank you for joining. Hari Om. See you all Thank you. next. Thank Thank you. Hari Om. Hari Om. Thank you. Hari Hari Om.